ॐ शांति शांति शांति। श्री गणेशाय नमः। अस्य श्रीरामरक्षा स्तोत्रमन्त्रस्य बुधकौशिक ऋषिः श्री सीतारामचन्द्रो देवता अनुष्टुप् छन्दः सीताशक्तिः श्रीमद्हनुमान् कीलकम् श्रीरामचन्द्र प्रीत्यर्थे रामरक्षा स्तोत्र जपे विनियोग। अथ ध्यानम्। ध्यायेदाजानुबाहुम् धृतशरधनुषम् बद्धपद्मासनस्थम् पीतम् वासो वसानम् नवकमलदलस्पर्धिनेत्रम् प्रसन्नम् वामाकारूढसीतामुखकमलमिललोचनम् नीरदाभम् नानालङ्कारदीप्तम् ददतमुरुजटामण्डलम् रामचन्द्रम्। चरितम् रघुनाथस्य शतकोटिप्रविस्तरम् एकैकमक्षरम् पुंसाम् महापातकनाशनम् ध्यात्वा नीलोत्पलश्यामम् रामम् राजीवलोचनम् जानकी लक्ष्मणोपेतम् जटामुकुटमण्डितम् सासीतूणधनुर्बाण पाणिम् नक्तम् चरान्तकम् स्वलीलया जगत्त्रातुम् आविर्भूतम् अजम् विभुम् राम रक्षाम् पठेत् प्राज्ञः पापग्निम् सर्वकामदाम् शिरो मे राघवः पातु बालम् दशरथात्मजः कौसल्येयो दृशो पातु विश्वामित्रः प्रियश्रुति घ्राणम् पातु मखत्रासा मुखम् सौमित्रिवत्सलः जिह्वाम् विद्यानिधि पातु कण्ठम् भरतवन्दितः स्कन्धौ दिव्यायुधः पातु भुजो भग्नेशकार्मुकः करो सीतापति पातु हृदयम् जामजज्ञजित मध्यम् पातु करध्वंसी नाभिम् जाम्बवदाश्रयः सुग्रीवेशकटी पातु शक्तिनी हनुमत्प्रभुः ऊरू रघुत्तम पातु रक्षकुलविनाशकृत जानुसेतुकृत् पातु जङ्घे दशमुखान्तकः पादो विभीषणः सीदः पातु रामोऽखिलम् वपुः एताम् रामबलोपेताम् रक्षाम् यः सुकृती पठेत् स चिरायुः सुखी पुत्री विजयी विनयी भवेत्। पातालभूतलयोम चारिणश्चद्मचारिणः न द्रष्टमपि शक्तास्ते रक्षितम् राम नामभिः रामेति रामभद्रेति रामचन्द्रेति वा स्मरन् नरो न लिप्यते पापैर्मुक्तिमुक्तिम् च विन्दति जगज्जैत्रेकमन्त्रेण रामनाम्नाभिरक्षितम् यः कण्ठे धारयत्यस्य करस्ता सर्वसिद्धयः वज्रपञ्जरनामेधम् यो रामकवचम् स्मरेत् अव्याहताद्य सर्वत्र लभते जयमङ्गलम् आदिष्टवान् यथा स्वप्ने राम रक्षामि माम् हरः तथा लिखितवान् प्रातः प्रबुद्धो बुधकौशिकः।
आरामकल्पवृक्षाणाम् विरामसकलापदाम् अभिरामसि लोकानाम् रामसीमांसन प्रभुः तरुणो रूपसम्पन्नो सुकुमारो महाबलो पुण्डरीकविशालाक्षो चिरकृष्णाजिनाम्बरो फलमूलाशिनो दान्तो तापसो ब्रह्मचारिणो पुत्रो दशरथसहितो भ्रातरो रामलक्ष्मणो शरण्यो सर्वसत्त्वानाम् श्रेष्ठो सर्वधनुष्मताम् रक्षकुलनिहन्तारो त्रायुताम् नो रघुत्तमो आत्सज्जवंशादिशुस्त्रशा वक्षया शुगविसङ्गसङ्गिनो रक्षणाय मम रामलक्ष्मणा वग्रतः पति तदेव गच्छताम् सन्नद्धकवची खड्गी चापबाणोधरो युवा गच्छन्मनोरथोऽस्माकम् राम पातु स लक्षणः रामो दाशरथी शूरो लक्ष्मणानोचरो बली काकुत्स्थपुरुषपूर्णः कौसल्ययो रघुत्तमः वेदान्त्यवेद्ययज्ञेशः पुराणपुरुषोत्तमः जानकी वल्लभ श्रीमान् अप्रमेयः पराक्रमः इत्येतानि जपन्नित्यम् मद्भक्तः श्रद्धयान्वितः अश्वमेधादिकम् पुण्यम् सम्प्राप्नोति न संशयः रामम् दुर्वादलश्यामम् पद्माक्षम् पीतवाससम् स्तुवन्ति नामभिर्दिव्ये न ते संसारिणो नराः रामम् लक्ष्मणपूर्वजम् रघुवरम् सीतापतिम् सुन्दरम् काकुत्स्थम् करुणार्णवम् गुणनिजम् विप्रप्रियम् धार्मिकम् राजेन्द्रम् सत्यसन्धम् दशरथतनयम् श्यामलम् शान्तमूर्तिम् वन्दे लोकाभिरामम् रघुकुलतिलकम् राघवम् रावणारिम् रामाय रामभद्राय रामचन्द्राय वेदसे रघुनाथाय नाथाय सीतायापतये नमः श्रीराम राम रघुनन्दन राम राम श्रीराम राम भर्ताग्रज राम राम श्रीराम राम रणकर्कश राम राम श्रीराम राम शरणं भव राम राम श्रीरामचन्द्र चरणो मनसा स्मरामि श्रीरामचन्द्र चरणो वचसा गृह्णामि श्रीरामचन्द्र चरणो शिरसा नमामि श्रीरामचन्द्र चरणो शरणं प्रपद्ये माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखा रामचन्द्रः सर्वस्वं मे रामचन्द्रो दयालुः नान्यं जाने नैव जाने न जाने दक्षिणे लक्ष्मणो यस्य वामे तु जनकात्मजा पुरतो मारुतिर्यस्य त्वं वन्दे रघुनन्दनम् लोकाभिरामं रणरङ्गधीरम् राजीवनेत्रं रोमोशनाथम् कारुण्यरूपं करुणाकरं तं श्रीरामचन्द्रं शरणं प्रपद्ये मनोजवं मारुततुल्यवेगम् जितेन्द्रियं बुद्धिमतां वरिष्ठं वातात्मजं वानुरयुक्तमुख्यं श्रीरामदूतं शरणं प्रपद्ये कूजन्तं राम रामेति मधुरं मधुराक्षरम् आरुह्य कविता शाखाम् वन्दे वाल्मीकिकोकिलम् आपदामपर्तारम् दातारम् सर्वसम्पदाम् लोकाभिरामम् श्रीरामम् भूयो भूयो नमाम्यहम् भर्जनम् भवबीजानाम् अर्जनम् सुखसम्पदाम् तर्जनम् यमदूतानाम् राम रामेति गर्जनम् रामो राजमणि सदा विजयते रामं रमेशं भजे
रामेणाभिहतानि चाचरचमो रामाय तस्मै नमः। रामान्नास्ति परायणं परतरं रामस्य दास्यस्म्यहम्। रामे चित्तलय सदा भवतु मे भो राम मामुद्धर। श्रीराम राम रामेति रमे रामे मनोरमे सहस्रनाम तत्तुल्यं राम नाम वरानने। इति श्रीबुधकौशिक विरचितं श्रीरामरक्षास्तोत्रं सम्पूर्णम्।